कश्चित् पुनः आह इदानीं भेदाभेद विषये विचारः क्रियते। तत्र सिद्धान्ती उक्तवान् जातिव्यक्त्योः भेदाभेदः इति। अत्र प्रश्नः क्रियते जातिव्यक्त्योः भेदाभेदः कथम् इति। समाधानम् उक्तमस्ति जातिव्यक्त्योः भेदाभेदः प्रमाणसिद्धः इति। इतः परम् अत्र विचारं कुर्मः। कश्चित् पुनः आह प्रतीतिरेव भेदाभेद अवभासिनी न संभवति इति विलक्षणरूपा प्रतीतिरिहि भेदावभासः। प्रतीत्यैव विरोधः स्फुरति। भेदाभेदयोः विरोधः प्रतीत्यैव स्फुरति। यया प्रतीत्या विरोधः भवता निराकृतः तथैव प्रतीत्यन्तरेण अस्माभिः भेदाभेद निरासः क्रियते इति। कथम् इति चेत् विलक्षणरूपा प्रतीतिरिहि भेदावभासः। विलक्षणरूपा प्रतीति विलक्षणाकारा प्रतीतिः भेदावभासः। अविलक्षणस्वरूपा प्रतीतिः अविलक्षणाकारा प्रतीतिः अभेदावभासः। योऽयं घटः सः नीलः तत्र अविलक्षणाकारा प्रतीतिः। विलक्षणाकारा प्रतीतिः योऽयं घटः सः न पटः इति विलक्षणाकारा प्रतीतिः। एकस्मिन्नेव वस्तुनि विलक्षणाकारा प्रतीतिः अविलक्षणाकारा प्रतीतिश्च कथं जायेत? तत् येन भेद प्रतिभास समये जातिरूपं व्यक्तिरूपं च प्रतीतं तेन अभेद प्रतीति वेलायां तयोः अन्यतरत् प्रत्येतव्यम्। भेद प्रतिभास समये जातिरूपं व्यक्तिरूपं च प्रतीतमस्ति। जातिः व्यक्तिश्च भिन्नतया प्रतीते। अभेद प्रतिभास समये तयोः अन्यतरत् प्रत्येतव्यम्। उभयोः एकमेव प्रत्येतुं शक्यते। तत्र एकस्य द्विः अवभासः अयं भवेत्। एकस्य द्विः अवभासः भवेत्। न पुनः इतरेण अभेदः प्रतीतः भवेत्। तत्र वदति जातिव्यक्त्योः भेदः अवगतः भवता किम् उच्यते? अभेदः अपि प्रतीयते इत्युच्यते। अभेद प्रतिपत्तिदशायां जातिव्यक्त्योः अन्यतरत् ज्ञातव्यं वर्तते। यतः अभेदः किल भवता प्रतीयते इत्युच्यते। अभेदः प्रतीयते इत्युक्तौ एकमेव वस्तु ज्ञातव्यं भवति। कथं? जातिः व्यक्तिश्च अभिन्ने इति ज्ञातव्यं। तत्र एकस्य द्विः अवभासः अयं भवेत्। एकस्यैव पदार्थस्य द्विः अवभासः जातिः व्यक्तिः इति अवभासः यदि भवति तर्हि एकस्यैव पदार्थस्य द्विवारं ज्ञानम् इति भविष्यति। अभेदावभासः इति। इदम् अवगतं वा? प्रतीत्या एकावभासः अविलक्षणरूपप्रतीत्या अपरावभासः। तत्रैव खण्डनं करोति सः। भेदप्रतिभाससमयः कः? योऽसौ बाहुळेयो गौः सोऽयं शाबळेयो न भवति। योऽसौ बाहुळेयो गौः सोऽयं शाबळेयः न भवति इति यः अवभासः सः अवभासः भेदप्रतिभासः। अभेदप्रतिभासः कः इति चेत् बाहुळेयो गौः शाबळेयो गौः अयमपि गौः तथा नास्ति। शाबळेयो गौः इति आकारः। शाबळेयो गौः इति अभेदप्रतिभासः। गौः इत्यनेन गोत्वम् उच्यते। शाबळेयः इत्यनेन व्यक्तिः उच्यते। तर्हि जातिव्यक्त्योः अभेदः प्रतीयते। योऽसौ बाहुळेयो गौः सोऽयं शाबळेयो न भवति इत्यत्र तु भेदः प्रतीयते इति भवता वक्तव्यम्। तत्र वदति भेदप्रतिभाससमये जातिरूपं व्यक्तिरूपं च येन पुरुषेण प्रतीतं तेन पुरुषेण अभेदप्रतीतिवेलायां तयोः अन्यतरत् प्रत्येतव्यम्। तयोः जातिव्यक्त्योः अन्यतरत् प्रत्येतव्यम्। तत्र एकस्य द्विः अवभासः अयं भवेत्। तत्र एकस्य द्विः अवभासः एकस्यैव द्विः अवभासः भवेत्।
अभेदः कथं प्रतीयते? भवान् शाबळे गौरयं शाबळेयः, गौः अयं शाबलेयः इति प्रतीतिम् अभेदप्रतीतिं मन्यते। गौः अयं शाबळेयः इति प्रतीतिं भवान् अभेदप्रतीतिं मन्यते, अभेदप्रतीतिं मन्यते। तत्र गोत्वस्य जातेः शाबळेय व्यक्तेश्च अभेदः प्रतीयते इति भवतः आशयश्चेत् तर्हि एक एव पदार्थः द्विवारं भाति इत्यर्थः। अभेदः भाति वा? गोत्वा भिन्नः शाबळेयः इति तु नास्ति। गोत्वा भिन्नः शाबळेयः इति भेदः इति बोधः तत्र नास्ति। अभेदः यदि भवान् वदति, अभेदं यदि भवान् वदति तदानीं एकमेव वस्तु गौः इति भाति, शाबळेयः इति भाति इति वक्तव्यं। तत्र अभेदः न प्रतीतः, अतः भेदाभेदयोः एकत्र प्रतीतिः नास्ति। कः आशयः? एकस्मिन् वस्तुनि भेदः अभेदश्च न प्रतीयते। भेदप्रतिभास समये जातिरूपं व्यक्तिरूपं च वस्तुद्वयं प्रतीतम्। अभेदप्रतीति समये एकमेव वस्तु द्विः भासते इति वक्तव्यम्। यथा भेदप्रतीति समये वस्तुद्वयं प्रतीयते इत्युच्यते, तथा अभेदप्रतीति समये एकं वस्तु प्रतिभासते इति वक्तव्यम्। तत्र सामान्यतः लोके पश्यतु, यत्र भेदः प्रतीयते तत्र वस्तुद्वयं प्रतीयते, यत्र अभेदः प्रतीयते तत्र यत्र अभेदः प्रतीयते तत्र एकस्यैव वस्तुनः द्विः अवभासः भवति, तावदेव। भेदप्रतीतिः अभेदप्रतीतिश्च एकत्र इति कुत्रापि नास्ति इति वदति, तदिदम् असारं। न हि वस्तुद्वयप्रतीतिरेव भेदप्रतीतिः तद्भावेऽपि अभावात्। तत्र वदति, त्वया किं पूर्वपक्षितं? भेदप्रतीतिर्नाम वस्तुद्वयप्रतीतिः, भेदप्रतीतिर्नाम वस्तुद्वयप्रतीतिः, अभेदप्रतीतिर्नाम वस्तुनः द्विः प्रतीतिः, एकस्य वस्तुनः द्विः प्रतीतिः। कुत्र एकस्मिन्नेव वस्तुनि भेदावभासः अभेदावभासश्च भवति इति प्रश्नः कृतः। तत्र वदति, भेदावभासो नाम वस्तुद्वयप्रतीतिः इति न वक्तव्यं। न हि वस्तुद्वयप्रतीतिरेव भेदप्रतीतिः तद्भावेऽपि अभावात्। वस्तुद्वयं प्रतीयते चेदपि भेदः कदाचित् न प्रतीयते। पश्यतु, शाबळेयः, बाहळेयः, देवदत्तः, यज्ञदत्तः इति प्रतीयते। देवदत्तः यज्ञदत्तः इति प्रतीयते चेदपि तयोः भेदः सर्वदा न प्रतीयते। यः पुरुषः देवदत्त यज्ञदत्तयोः वैलक्षण्यं न जानाति सः भेदं न प्रत्येति। तदेव वदति, तद्भावेऽपि वस्तुद्वयप्रतीति सद्भावेऽपि भेदप्रतीतेः अभावः कुत्रचित् वर्तते। कथं? प्रथमं व्यक्तिदर्शनेऽपि हि अस्ति जातिव्यक्त्योः द्वयोः प्रतीतिः। प्रप्रथमं व्यक्तिं पश्यति, तदेव सम्मुग्धाकारम् इति निर्विकल्पकम् उच्यते किल यतैः। तदानीं जातिः व्यक्तिः उभयोऽपि प्रतीयते, परन्तु द्वयोः भेदः न प्रतीयते। कदा भेदः प्रतीयते? व्यक्त्यन्तरदर्शनेन तु जातेः अन्वयात् पूर्वव्यक्तेश्च व्यतिरेकात् अन्वयव्यतिरेकाभ्यां जातिव्यक्त्योर्भेदः अवधार्यते इति भवतोऽपि सिद्धान्तः। तार्किकं प्रति वदति, प्रथमतः कश्चन पुरुषः निर्विकल्पकं प्राप्तवान्, तदानीं जाति व्यक्ति गुण नामादिकं सर्वं ज्ञायते, जाति व्यक्त्यादिकं सर्वं ज्ञायते। परन्तु जाति व्यक्त्यादिकं सर्वमपि ज्ञायते, परन्तु भेदप्रतीतिर्नास्ति। कदा भेदप्रतीतिर्भवति? यदा अयं पुरुषः व्यक्त्यन्तरं पश्यति। यदा अयं पुरुषः व्यक्त्यन्तरं पश्यति तदानीं व्यक्त्यन्तरेऽपि जातेः अन्वयं पश्यति। इदं गोत्वं तत्र अन्यस्मिन्नपि
व्यक्तिविशेषे अस्ति इति जानाति जानाति चेत् तत्र इयं जातिः पूर्वव्यक्तौ दृष्टा परन्तु इदानीं पूर्वव्यक्तिः इदानीं नास्ति जातिमात्रम् अनुवर्तते अन्वयव्यतिरेकाभ्यां जातिव्यक्त्योर्भेदः अवधार्यते यदि जातिव्यक्त्योः अभेदः स्यात् तर्हि यदा जातिः व्यक्त्यन्तरे दृश्यते अनुवर्तते तदानीं पूर्वव्यक्तिरपि अत्र आगच्छेत् पूर्वव्यक्तिस्तु तत्रैव तिष्ठति जातिमात्रम् अन्यव्यक्तौ आगच्छति तेन किं ज्ञायते जातिव्यक्त्योः भेदः अस्ति इति ज्ञायते किल पिता अस्ति पुत्रः अस्ति तयोः अभेदः ज्ञायते अनेन पितरं जानाति पुत्रं च जानाति तयोर्भेदः न ज्ञायते अभेदो न ज्ञायते भेदः न ज्ञायते यदा तावत् पितरं त्यक्त्वा पुत्रः अन्यत्र दृष्टः तदानीं किं ज्ञायते ओह पिता अन्यः अयम् अन्यः इति ज्ञायते तथा देवदत्तम् उपलभ्य कालान्तरे तत्सदृशं यज्ञदत्तं दूरात् पश्यन् देवदत्तम् उपलभ्य कालान्तरे तत्सदृशं यज्ञदत्तं दूरात् पश्यन् पूर्वोपलब्धं च देवदत्तं स्मरन् वस्तुतः तद्विलक्षणमेव पुरुषद्वयं प्रत्येति तत्र तद्विलक्षणं पुरुषद्वयं प्रत्येति तथापि न भेदम् अवधारयति भेदं नावधारयति पूर्वं देवदत्तः दृष्टः तत्सदृशः यज्ञदत्तः अनन्तरं दूरात् दृष्टः तस्मिन् समये पूर्वोपलब्धः देवदत्तः स्मर्यते तदानीं वस्तुतः तद्विलक्षणमेव पुरुषद्वयं प्रत्येति अवगतं वा वस्तुतः तद्विलक्षणमेव पुरुषद्वयं प्रत्येति तथापि न भेदम् अवधारयति तथापि भेदावधारणं नास्ति संशेति किं स एवायं देवदत्तः किं वा अन्यः इति अस्य संशयः भवति स एवायं देवदत्तो वा किं वा अन्यः इति तस्माद् वस्तुद्वय प्रतीतिरेव भेद प्रतीतिः इति अयुक्तं वस्तुद्वय प्रतीतौ सत्यामपि भेदः न प्रतीयते भेदो यदि प्रतीयते स एवायं देवदत्तः कुत अन्यः इति प्रश्नः एव नागच्छति अतः वस्तुद्वयं प्रतीयते चेत् भेदः प्रतीयते इत्येव वक्तुं न शक्यते इति तथा तमेव देवदत्तं कालान्तरे दूरात् पश्यतु देवदत्तः पूर्वं दृष्टः कालान्तरे तत्सदृशः यज्ञदत्तः दूरात् दृष्टः तत्र संशयो भवति अनेन संशयेन किं ज्ञायते वस्तुद्वयं दृष्टं चेदपि भेदो न दृष्टः इति ज्ञातम् इदानीम् अन्यथा पश्यतु देवदत्तः कालान्तरे दूरात् दृष्टः पूर्वं दृष्टः कालान्तरे दूरात् दृष्टः तदानीं किं स एवायम् उत अन्यः इति सन्देहः वर्तते वस्तुतः एकं वस्तु प्रतीयन्नपि सन्दिहानः वर्तते अभेदं न अवधारयितुम् अलं भवति एवञ्च वस्तुद्वय प्रतीतिरेव भेद प्रतीतिः एकवस्तु प्रतीतिरेव अभेद प्रतीतिः इति उभयमपि नास्ति भेद प्रतीतिर्नाम अन्योयम् इति बुद्धिः अनन्यः अयम् इति बुद्धिः अभेद बुद्धिः इति अत्र पश्यतु कश्चन पुरुषः शाबलेयं बाहुलेयं च उपलभते अयं गौः अयमपि गौः इति अभेदावभासः वर्तते गोत्वात्मना अभेदः अयं गौः अयमपि गौः इति अभेदावभासः शाबलेयात् बाहुलेयः अन्यः इति बुद्धिः भेदावभासः एवञ्च भिन्नाभिन्नत्वं भवति पश्यतु अयं गौः अयमपि गौः तत्र किं भवति उभयत्रापि गौः इति अभेदावभासः अयमपि गौः अपि शब्दः अत्र उल्लेखाय स्वीकृतः अपि शब्दः तेन अयं गौः अयमपि गौः इति अभेदावभासः वर्तते तत्र अयं गौः अयमपि गौः इति अभेदावभासः तत्र अभेदावभासस्थले किं ज्ञायते जात्यात्मना अभेदः ज्ञायते शाबलेयः बाहुलेयाद् अन्यः अथवा बाहुलेयः शाबलेयाद् अन्यः इति बुद्धिः भवति तत्र तु भेदः भासते
अत्र प्रश्नः क्रियते भो शाबलेयात् बाहुलेयः अन्यः इति अनेन व्यक्त्योः किल परस्परं भेदः भासते व्यक्त्योः किल परस्परं भेदः भासते जातिव्यक्त्योर्भेदः कथं भासते प्रश्नः ज्ञातो वा अन्यश्च अन्यः शाबलेयात् बाहुलेयः भेदावभासः इत्युक्तं तत्र किं भासते जातिव्यक्त्योः भेदः न भासते व्यक्तिद्वयस्य परस्परं भेदः भासते एवं किल जातिव्यक्त्योः भेदः भासते इति कथं वक्तुं शक्यते प्रश्नः ज्ञातो वा इति चेत् तत्र एवं वक्तव्यं तत्र अयं गौः अयमपि गौः अयं गौः अयमपि गौः इति अयं गौः अयमपि गौः इति अभेदावभासः इति भवति अभेदावभासः कस्य भवति कयोः भवति गोत्वरूपजातेः व्यक्तेश्च अभेदावभासः भवति अयं गौः अयमपि गौः गौः इति शब्देन गोत्वम् उच्यते एवञ्च व्यक्तिद्वये गोत्वतादात्म्यं भासते व्यक्तिद्वये गोत्वतादात्म्यं भासते इदं मनसि धर्तव्यं गौः इति शब्दस्य गोत्वमर्थः व्यक्तिद्वयस्य गोत्वतादात्म्यं ज्ञायते गोत्वतादात्म्यापन्नौ इमौ पदार्थौ तयोः परस्परं भेदः अन्यः शाबलेयात् बाहुलेयः इति भासते तदानीं किं भवति जात्यात्मना अभिन्नयोरेव व्यक्त्योः जात्यात्मना अभिन्नयोरेव व्यक्त्योः भेदोऽपि भवति इदं मनसि धर्तव्यं तत्र भेदः अभेदश्च एकत्र भवति इति वदन्ति किल जातिव्यक्त्योः भेदाभेदः इति उच्यते वस्तुतः एवं परिष्कृत्य वक्तव्यं जातिव्यक्त्योर्भेदाभेदः नाम जात्यात्मना व्यक्तिद्वयस्य अभेदः इत्यर्थः जात्यात्मना व्यक्तिद्वयस्य अभेदः इत्यर्थः व्यक्त्यात्मना व्यक्तिद्वयस्य परस्परं भेदः इत्यर्थः जात्यात्मना व्यक्तिद्वयस्य परस्परम् अभेदः इत्यर्थः व्यक्त्यात्मना च जातिव्यक्त्योः भेदः व्यक्त्यात्मना भेदः इत्यस्य कोऽर्थः व्यक्त्यात्मना व्यक्तिद्वयं परस्परं भिन्नम् इत्यर्थः अवगतं वा इदानीं कश्चित् पुनराह इति पूर्वपक्षः कथं समाहितः इति चेत् पूर्वपक्षी वदति कश्चित् इति पूर्वपक्षी उक्तवान् विलक्षणरूपा प्रतीतिर्भेदावभासः अविलक्षणरूपा प्रतीतिः अभेदावभासः इति कृत्वा पूर्वपक्षः कृतः सिद्धान्तः कः तत्र वस्तुद्वय प्रतीतिः एव भेदावभासः नास्ति एकवस्तुनः प्रतीतिः अभेदावभासः एकवस्तुनः अभेदावभासः एकवस्तुनः प्रतिभासः अभेदावभासः इति पूर्वपक्षिणा उक्तं न युक्तं पश्यतु पूर्वपक्षी किम् उक्तवान् भेदप्रतिभासो नाम पूर्वपक्षी किम् उक्तवान् भेदप्रतिभासो नाम जातेः व्यक्तेश्च अवभासः वस्तुद्वय अवभासः इत्युक्तवान् अभेदावभासो नाम तयोः अन्यतरत् प्रत्येतव्यम् इत्युक्तवान् अनयोर्मध्ये एकं यदि प्रतीयते अभेदावभासः जातिव्यक्त्योर्मध्ये एकं वस्तु यदि प्रतीयते तदानीम् अभेदावभासः पूर्वपक्षी उक्तवान् तथा च तत्र एकस्य द्विः अवभासोऽयं भवेत् न पुनः इतरेण अभेदः प्रतीतो भवति इति यत्र तावत् कश्चित् इति उक्तस्य पूर्वपक्षस्य पुनः समन्वयं कुर्वन् अस्मि अहं तत्र ईषत् क्लेशः अस्ति तत्र किं ते उक्तवन्तः भेदावभासो नाम विलक्षणरूपा प्रतीतिः अभेदावभासो नाम अविलक्षणरूपा प्रतीतिः का नाम विलक्षणरूपा प्रतीतिः इति चेत् वस्तुद्वयस्य यदि प्रतीतिर्भवति सा प्रतीतिः विलक्षणरूपा प्रतीतिः यः पुरुषः
वस्तुद्वयं प्रतीतवान् सः अभेदं प्रत्येति इत्युक्तौ तेन किं प्रत्येतव्यम्? अनयोर्मध्ये एकमेव वस्तु प्रत्येतव्यम्। पूर्वपक्षी वदति, तत्र पूर्वपक्षम् अहं पूर्वपक्षं पुनः स्पष्टीकरोमि। कश्चित् इति जातिः व्यक्तिश्च परस्परं भिन्ने इति ज्ञातव्यं चेत् आकारः कथं भवति? वस्तुद्वय विषयक ज्ञानं भवति। अस्तु, अनयोर्वस्तुनोः अभेदः प्रतीयते इत्युक्तौ कोऽर्थः? एकं वस्तु एव प्रत्येतव्यं भवति। एकं वस्तु एव यदि प्रतीयते तदानीम् अभेदः प्रतीयते इत्यर्थः। परन्तु तथा प्रतीतिर्नास्त्येव। गौरयं शाबळेयः इति किल अभेदप्रतीतिं भवान् वदति। गौरयं शाबळेयः इति अभेदप्रतीतिं भवान् वदति। शाबळयो नाम व्यक्तिः, गौर्नाम गोत्वं। तत्र अनयोः अभेदः प्रतीयते इति वदति। अभेदः प्रतीयते चेत् एकवस्तुनः एव प्रतीतिः स्यात्। अभेदः प्रतीयते इत्युक्तौ एकवस्तुनः एव प्रतीतिः स्यात्। अवगतं वा? एकस्य वस्तुनः एव प्रतीतिः स्यात्। परन्तु अत्र गौः अयं शाबळेयः इति जातेः व्यक्तेश्च प्रतीतिर्भवति। तर्हि भवता किं वक्तव्यं? गोत्वं शाबळेश्च एकमेव, तयोः द्विः अवभासः भवति। घटः कलशः इति वक्तव्यं। तत्र अभेदः न प्रतीयते। अभेदः न प्रतीयते। अन्यतरत् यदि प्रतीयते तदानीम् अभेदः प्रतीयते। अन्यतर तयोः वस्तुनोः अन्यतरत् यदि प्रतीयते तदानीम् अभेदः प्रतीतः इति वक्तुं शक्यते। वस्तुद्वयं प्रतीतं भवतः आकारः एवम् उच्यते, गौः अयं शाबळेयः इति उच्यते। तर्हि किम् आयाति? तर्हि किम् आयाति? एकस्य द्विः अवभासः इत्येव आयाति। अभेदः तत्र प्रतीयते इति नायाति इति भेदाभेदयोः एकत्र प्रतीतिर्नास्ति इति पूर्वपक्षी उक्तवान्। सिद्धान्ते खण्डनं तु किम् उक्तमस्ति? वस्तुद्वयप्रतीतिः एव भेदप्रतीतिः इति नास्ति। भेदप्रतीतिः तदपेक्षया अन्या भवति। वस्तुद्वयं प्रतीतं चेदपि भेदप्रतीतिर्नास्ति। एक वस्तुनि गृहीतेपि अभेदप्रतिपत्तिः कदाचित् नास्ति। स एवायं देवदत्तो वा न वा इति संशयति जनाः इति। एवञ्च भिन्नाभिन्नत्वं सम्भवत्येव। भिन्नाभिन्नत्वम् इत्यस्य विवरणं मया कृतं, तत् अवश्यं ज्ञातव्यं। तत् भिन्नाभिन्नत्वं नाम जात्यात्मना अभेदः, व्यक्त्यात्मना भेदः। व्यक्त्यात्मना भेदः इत्यस्य व्यक्तिद्वय भेदः इत्यर्थः। जात्यात्मना अभेदः इत्युक्तौ व्यक्तिद्वयस्य जात्यात्मना अभेदः इत्यर्थः। ननु अनुवृत्ता नित्या अनुत्पत्ति विनाश धर्मा च जातिः विपरीत स्वभावा च व्यक्तिः कथं तयोः ऐक्यं? जातिस्तु नित्या, उत्पत्ति विनाश रहिता, अनुत्पत्ति विनाश धर्मा। धर्मात् अनिच् केवलात् इति सूत्रम्। अनिच् भवति मनुष्य धर्मा इति। विपरीत स्वभावा च व्यक्तिः कथं तयोः ऐक्यम् इति। व्यक्तिस्तावत् अनित्या, उत्पत्ति धर्मा विनश्यति च। न हि एकमेव वस्तु अनुवृत्तं व्यावृत्तं नित्यम् अनित्यम् उत्पत्ति विनाश धर्मकम् अधर्म अतद्धर्मकञ्च संभवति त्रैलोक्य संकर प्रसंगात्। एकमेव वस्तु अनुवृत्तं नाम पूर्व व्यक्ति वृत्तित्वे सति एतद् व्यक्ति वृत्ति इत्यर्थः। तत्र एकमेव वस्तु व्यक्तिद्वय वृत्ति इति वक्तुं न शक्यते। एकमेव वस्तु व्यक्तिद्वये नास्ति इत्यपि वक्तुं न शक्यते। एकमेव वस्तु नित्यम् अनित्यं च भवितुं नार्हति। उत्पत्ति विनाश धर्मकम् उत्पत्ति विनाश धर्मकत्व अभाववत् नाम अतद्धर्मकं नाम अविनाश धर्मकम् अनुत्पत्ति धर्मकं च न भवितुम् अर्हति। तथा सति त्रैलोक्य संकर प्रसंगात्। एवं सति किं कथं संकरः इति प्रदर्शयति। जातिरपि एवं अनित्यत्वादि धर्मा स्यात्। जातो अनित्यत्वादिकं भवेत्, व्यक्तौ अपि नित्यत्वादिकं भवेत्। व्यक्तौ नित्यत्वादिकं भवेत्।
नैष दोषः नानाकारं हि तद्वस्तु एकं वस्तु नानाकारं वर्तते केनचित् आकारेण नित्यत्वादिकं केनचिच्च अनित्यत्वादिकं बिभ्रत् न विरोत्स्यते इति वस्तु नानाकारं वर्तते एकाकारेण नित्यत्वादिकं बिभर्ति केनचिच्च आकारान्तरेण अनित्यत्वादिकं बिभर्ति अवगतं वा केनचित् आकारेण नित्यत्वादिकं बिभर्ति केनचित् आकारेण अनित्यत्वादिकं बिभर्ति जातिरपि व्यक्तिरूपेण अनित्या व्यक्तिरपि जातिरूपेण नित्या भवति अवगतं वा नानाकारं हि तद्वस्तु इति नानाकारं हि तद्वस्तु तद्वस्तु नाम गो व्यक्तिः इति मन्यताम् व्यक्तिः जात्याकारेण नित्या भवति व्यक्त्यात्मना अनित्या भवति एकमेव वस्तु जातिव्यक्त्यात्मकं भवति एकमेव वस्तु जातिव्यक्त्यात्मकं भवति अत्र वस्तुशब्देन व्यक्तिरेव ग्रहीतुं शक्यते खलु व्यक्तिः एवं स्वीकर्तुं शक्यते चिन्ता नास्ति परन्तु जाति स्वीक्रियते चेत् न उपपादयितुं शक्यते इदं तथा नास्ति उपरि उपरि पङ्क्तिरस्ति पश्यतु जातिरपि व्यक्तिरूपेण अनित्या व्यक्तिरपि जात्यात्मना नित्या इति अयम् एकं वस्तु नानाकारं वर्तते एकं वस्तु जात्याकारं व्यक्त्याकारं च वर्तते वस्तुपदेन व्यक्तिः स्वीकर्तव्या इति नास्ति एकं वस्तु जात्याकारं व्यक्त्याकारं च वर्तते एकैकेन आकारेण एकैकं भवति इति एकैक आकारेण एकैकं भवति इति यत्तु सर्वगता व्यक्तिगता वा जातिरिति विकल्पितं तत्र जातिः सर्वगता चेत् मध्ये कुतः नोपलभ्यते व्यक्तिद्वय मध्ये जातिः कुतः नोपलभ्यते न जातिः व्यक्तिमात्र गता चेत् तत्र विकल्पः कृतः व्यक्तिः नष्टा चेत् सा जातिः कुत्र गच्छति नूतन व्यक्तिः उत्पन्ना चेत् तत्र कथं जातिः आगच्छति इत्यादि प्रश्नः कृतः यत्तु सर्वगता व्यक्तिगता वा जातिरिति विकल्पितं तदपि व्यक्त्यात्मत्व अभिधानादेव परिहृतं जातिः सर्वगता वा व्यक्तिगता वा इति विचारः मास्तु जातिः व्यक्त्यात्मभूता नाम जातिव्यक्त्योः अस्माभिः भिन्नाभिन्नत्वम् उक्तं भिन्नाभिन्नत्वम् उक्तं चेत् इयं जातिः व्यक्तिभिन्नस्थले न भवति इयं जातिः व्यक्तिभिन्नस्थले न भवति इति आगतं व्यक्तेर्हि असौ आत्मा कथम् अन्यत्र स्यात् जातिः व्यक्तेः आत्मा नाम व्यक्त्यभिन्ना इत्यर्थः व्यक्त्यभिन्ना इयं जातिः कथम् अन्यत्र स्यात् इति नन्वेवं व्यक्तिदेशे व्यक्त्युत्पत्तेः प्राग् अविद्यमाना जातिः कथं तत्र पश्चात् भवति अस्तु जातिः व्यक्तावेव अस्ति अन्यत्र नास्ति इति भवता उच्यते व्यक्त्युत्पत्तेः प्राग् जातिः तत्र नास्ति कथं पश्चात् भवति कथं व्यक्तिः उत्पन्ना चेत् तत्र जातिः कथं भवति इति प्रश्नः तत्र वदति व्यक्तिः स्वकारणात् जायते कारणसमूहात् जायते इति वा भवतु व्यक्तिः स्वकारणसमूहात् जायते स्वकारणसमूहात् जायमाना व्यक्तिः जातिविशिष्टा जायते इति स्वीक्रियते जातिविशिष्टा जायते इति स्वीक्रियते इति तत्र प्रश्नः तत्र अविद्यमाना जाति कथं व्यक्त्या सम्पद्यते पूर्वं व्यक्तिः अत्र नासीत् तत्र अविद्यमाना जातिः कथं व्यक्त्या सम्पद्यते तत्र अविद्यमाना जातिः कथं व्यक्त्या सम्पद्यते न ह्यसौ ज्ञायते वा प्रश्नः क्रियते व्यक्ता एव जातिरस्ति अन्यत्र नास्ति तत्र अविद्यमाना जातिः व्यक्तिः यदा जायते स्वकारणवशात् तदानीं तत्र भवति इति कथम् इति चेत् न ह्यसौ तदानीमेव तत्र उत्पद्यते नित्यत्वात् तत्र उत्पद्यते इति वक्तुं न शक्यते जातिर्नित्यत्वात् न च अन्यतः आगच्छति अमूर्तत्वात् अन्यतः आगत्य प्रविशति इत्यपि वक्तुं न शक्यते तर्हि किम् इति चेत् उच्यते योऽपि देशान्तरात् आगत्य
अनेन देशेन संयुज्यते सोपि प्राग् अस्मिन् देशे अविद्यमान एव कथम् अनेन देशेन संयोगम् अनुभवति कारणवशात् इति व्यक्तम्। इदानीं प्रश्नः क्रियते, अयं नूतनः विषयः, इदं समाधानं मुक्तावली ग्रन्थेपि वर्तते। मुक्तावल्यां टिप्पण्यां हरिराम शुक्ल महाशयैः इदमेव समाधानं लिखितमस्ति, संक्षेपेण लिखितमस्ति। तत्र मूलमिदमेव पार्थसारथिमिश्रस्य वचनं। किं तत्र वक्तव्यम् इति चेत् योऽपि देशान्तरादागत्य अनेन देशेन संयुज्यते। पश्यतु, भूतले कश्चन घटः वर्तते। तस्मिन् घटे देशान्तराद् आगत्य कश्चन वायुः संयुक्तो भवति। वायुः अन्यत्र वर्तते, स वायुः देशान्तराद् आगत्य घटे संयुक्तो भवति। योऽपि देशान्तराद् आगत्य अनेन देशेन संयुज्यते सोऽपि प्राग् अस्मिन् देशे अविद्यमान एव। सः प्राग् अस्मिन् देशे अविद्यमानः कथम् अनेन देशेन संयोगम् अनुभवति? अनेन घटेन अयं वायुः कथं संयोगम् अनुभवति इति प्रश्नः। किं भवान् समाधानं वदति? कारणवशात् इति वक्तव्यं। कारणवशात् किं भवति? वायुः तत्र वाति, अन्यत्र वाति। तं वायुं, सः वायुः अत्र घटे सम्बद्धो भवति। तत्र कारणं किं? लौकिकरीत्या वयं वदामः, अत्र किञ्चित् स्थलं लब्धम्, अतः सा वायुः अत्र आगतः, एवम् उच्यते किल। यत्र तु अन्तरं लभ्यते, अवकाशो लभ्यते, तत्र वायुः प्रविशति। तत्रत्य वायुः यदि दृढः भवति, अत्र वायुः अदृढः भवति, तदानीम् अवकाशः न लब्धश्चेदपि महान् वायुः एतं वायुम् अभिभूय तिरस्कृत्य अत्र घटे पतति। एतादृशं किञ्चित् कारणं वयं वदामः किल, तद्वत् अत्रापि कारणं भवितुमर्हति। एवं जातिरपि कारणवशादेव व्यक्तिसम्बन्धम् अनुभवति। जातिः नित्या भवतु, जातिर्नित्या भवतु, तथापि कारणवशादेव जातिः व्यक्तिसम्बन्धम् अनुभवति। अवगतं वा? जातिः व्यक्तिसम्बन्धं कारणवशादेव अनुभवति, कारणवशादेव अनुभवति। इयांस्तु विशेषः संयुज्यमानः पूर्वत्र अवस्थितः अनन्तरदेशेन प्रथमं संयुज्यते। परन्तु संयोगस्थले अत्र च कश्चन भेदः वर्तते। संयुज्यमानः वायुः कुत्रचित् वर्तते, अनन्तरं पार्श्वदेशं प्रति आगच्छति, अनन्तरं तद् अनन्तरदेशं प्रति आगच्छति। किं वदन्ति किल, गजा वर्धा, किम् एतादृश शब्दाः वर्तन्ते किल। ते किं भवन्ति? ते सर्वेपि वातविशेषाः, जञ्झावाताः भवन्ति। किम् उच्यते? अयं वातः इदानीं तत्र अस्ति, इदानीम् अत्र अस्ति इति वदन्ति किल। एवं क्रमेण आगत्य देशान्तरसंयोगं प्राप्नोति। परन्तु जातिः तथा भवितुं नार्हति, अमूर्तपदार्थः। प्रथमतः जातिः तत्र आसीत्, इदानीम् अत्र आगत्य संयुनक्ति इति वक्तुं न शक्यते। तादात्म्यसमवाययोस्तु अनन्तरदेशम् अनपेक्षैव स्वकारणतो निष्पत्तिः। तादात्म्यं सम्बन्धः अस्माकं मते, अस्माकं पार्थसारथिमिश्रमते तादात्म्यं सम्बन्धः। सः समवायं न स्वीकरोति। समवायः नैयायिकादिभिः स्वीक्रियते। अस्तु, तादात्म्यं वा भवतु समवायो वा भवतु, तत्र अनन्तरदेशापेक्षा नास्ति। संयोगस्तु अनन्तरदेशम् अपेक्षते। यतः व्यवहितदेशे संयोगः न भवति, व्यवहितदेशे संयोगः न भवति। तत्र पार्श्वगृहे लड्डु भवति इति मन्यताम्। अस्माकं हस्तः अत्र भवति, तेन लड्डुना अस्माकं संयोगः कथं भवति? तदे अत्र हिमवद् विन्ध्ययोः इति दृष्टान्तः उच्यते। हिमवद् विन्ध्ययोः इति दृष्टान्तः। अतः
तत्र पार्श्वदेशस्थ लड्डु अस्ति किल तस्य अस्माकं हस्तस्य सम्बन्धः अपेक्षितश्चेत् अस्माभिः तत्र गन्तव्यम् अथवा लड्डु वा अत्र आगच्छेत् उभयोर्मध्ये एकं भवेत् परन्तु समवायस्य विषये तथा नास्ति समवायस्य विषये तथा संयोगविषये तथा अस्ति समवाय देशान्तरं देशसम्बन्धम् अनपेक्ष्यैव स्वकारणतः निष्पद्यते स्वकारणतः जातिसम्बन्धस्य यत् कारणं तत् तस्मात् कारणात् जातिसम्बन्धः जायते इत्यर्थः जातिः इति न वक्तव्यं जातिस्तु नित्या जातेः कारणं न भवति अवगतं वा एवञ्च किं जातं जातिः व्यक्त्या सह सम्बध्यते यदा व्यक्तिः जायते तदा जातिसम्बद्धैव जायते इति न हि यः संयोगस्य स्वभावः स एव तादात्म्यस्य समवायस्य वा अङ्गीकर्तव्यः संयोगस्य स्वभावः एवमस्ति क्रमेणैव संयोगः सम्भवति अन्यस्मात् आगत्यैव अन्यस्मात् तत्र देशान्तरसम्बन्धः इति रीत्यैव संयोगः भवति समवायः कथं भवति इति समवायस्यापि तथैव किल इति न प्रष्टव्यं जातिर्नित्या जातिसम्बन्धो नाम जातिसमवायः एवं देशान्तरसम्बन्धपूर्वकमेव भवति इति न निर्बन्धः अतः जातिः अमूर्तपदार्थः कथं तत्र चलति गच्छति इति न प्रष्टव्यं विलक्षणस्वभावत्वात् भावाः तत्र विलक्षणस्वभावाः भवन्ति न हि यथा घटो भवति तथा पटो भवति तस्मात् अदोषः यद्वा अस्तु सर्वगतं सामान्यं द्वितीयपक्षः सामान्यं सर्वगतम् इत्येव भवतु न च सर्वत्र उपलब्धिप्रसङ्गः इदं तु सुलभम् इदं समाधानम् अति सुलभं कुतः इति चेत् सर्वत्र किं भवति सामान्यं भवति सर्वत्र सामान्यं भवति चेत् यत्र यत्र घटः पटः उत्पद्यते तत्र तत्र तस्य सम्बन्धः भवति यथा तत्र अस्माकं नाळजलं भवति किल नाळजलं भवति गृहे सर्वत्र नलं भवति यत्र यत्र जलम् अपेक्षितं तत्र तत्र तस्य एवं परिवर्तनं क्रियते चेत् उपरि वर्तमानस्य तस्य परिवर्तनं क्रियते चेत् तत्र जलम् आगच्छति तद्वत् सर्वत्र जातिः वर्तते घटः उत्पद्यते चेत् तत्र जातिसम्बन्धः घटो भवति इति तर्हि सर्वत्र उपलब्धिर्भवतु सर्वत्र भवति चेत् यत्र घटो नास्ति तत्रापि घटत्वरूपजातिः उपलभ्यताम् इति चेत् व्यक्तीनाम् अभिव्यञ्जकत्वात् व्यक्तयः अभिव्यञ्जिकाः भवन्ति जातिः सर्वत्रैव अस्ति परन्तु व्यक्तिभिः जातिः अभिव्यज्यते इति स्वीक्रियते सर्वगतमपि सामान्यं व्यक्तेरेव आत्मा तत्समवेतं वा सर्वगतमपि सामान्यं जातिः व्यक्तेरेव आत्मा व्यक्त्यभिन्ना जातिः तत्समवेतं वा इति नैयायिकमतरीत्या उच्यते इदानीं बौद्धः पूर्वपक्षी जातिखण्डनं बौद्धः करोति नैयायिकेन मीमांसकेन च समाधानं वक्तव्यम् अतः अयं ग्रन्थकारः नैयायिकमपि सः स्वीकरोति तस्यापि समर्थनं करोति संयुक्तसमवायसन्निकर्षेण च सामान्यस्य उपलम्भः कथं भवति संयुक्तसमवायसन्निकर्षेण भवति तेन च सन्निकर्षः व्यक्तिदेशे एव सम्भवति न अन्यत्रेति न सर्वत्र उपलब्धिः एवञ्च सन्निकर्षः व्यक्तिदेशे एव सम्भवति न अन्यत्रेति न सर्वत्र उपलब्धिः सन्निकर्षः कुत्र भवति व्यक्तिदेशे एव सम्भवति नान्यत्र इति सर्वत्र उपलब्धिः यत्र तु व्यञ्जकमस्ति तत्र किल व्यक्तिस्तावत् व्यञ्जकदेशे किल भवति प्रदीपस्य प्रभा यत्र भवति तत्रैव घटः उपलभ्यते प्रदीपस्य प्रभा अत्र भवति घटः उपलभ्यते अन्यत्र वा न अभेदेपि जातिव्यक्त्योः भेदस्यापि विद्यमानत्वात् नित्यत्वानित्यत्वादिवत् सर्वगतत्व असर्वगतत्व अपि न अनुपन्नम् जातिव्यक्त्योः अभेदः वर्तते
भवतु भेदोपि वर्तते एवञ्च भेदाभेदौ वर्तेते इति कृत्वा जातेः नित्यत्वमपि वर्तते भिन्नत्वात् नित्यत्वम् अनित्यत्वं व्यक्ति अभिन्नत्वात् अनित्यत्वं सर्वगतत्वम् असर्वगतत्वं व्यक्तेः असर्वगतत्वात् जातेः असर्वगतत्वं व्यक्तेः असर्वगतत्वात् जातेः असर्वगतत्वं जातेः जाते तावत् सर्वगतत्वं तावत् जात्यात्मना भवति यत्तु कार्त्स्नेन वा अवयवशो वा वृत्तिरिति विकल्पितम् अत्र कश्चन प्रश्नः कृतः इयं जातिः कार्त्स्नेन व्यक्तौ वर्तते वा अवयवशो वा वर्तते वा कार्त्स्नेन वर्तते चेत् अन्यत्र न स्यात् इयं जाति एकस्मिन् घटे वर्तते अन्यत्र घटे न स्यात् अवयवशः वर्तते इति पक्षे अवयवशः इयं जातिः वर्तते इति पक्षे अवयवशः इयं जातिः वर्तते इति चेत् तदपि अयुक्तम् अवयवशः वर्तते इति चेत् तदपि अयुक्तं कुतः इति चेत् जातेः अवयवाः सन्ति वा जातेः एकः अवयवः अस्मिन् घटे वर्तते जातेः अपरः अवयवः अन्यस्मिन् घटे वर्तते इति तु नास्ति किल इति तदपि अयुक्तं भेदापेक्षं हि कार्त्स्न्यं न च सामान्यस्य स्वरूपतः अवयवतो वा भेदोऽस्ति एकत्वात् अनवयवत्वाच्च कार्त्स्न्यम् इति उच्यते किल कार्त्स्न्यम् इति शब्दः कुत्र भवति अयं कार्त्स्न्येन भूतले उपविशति इत्युक्तः भूतले नास्ति आसन्दिकायां कार्त्स्न्येन उपविशति इति कथं भवति तस्य दश अवयवाः सन्ति चेत् तस्य दश अवयवाः सन्ति चेत् दशापि अवयवाः आसन्दिकायां सन्ति इत्यर्थः डोलायां कार्त्स्न्येन उपविशति इत्यस्य अर्थः तस्य सर्वेपि अवयवाः डोलायां सन्ति इत्यर्थः एवं किल तर्हि भेदापेक्षायाम् इदं सर्वं भवति अवयवाः भिन्नाः भवन्ति कार्त्स्न्येन इति तु भेदापेक्षां हि कार्त्स्न्यं भेदः यत्र अस्ति तत्रैव कार्त्स्न्य शब्दः भवति कार्त्स्न्यं कार्त्स्न्येन सः अत्र अस्ति कार्त्स्न्येन तत्र नास्ति इत्यादिकं तु कथं भवति भेद अवयवाः यत्र बहवः सन्ति तत्र कार्त्स्न्येन इति प्रयोगः भवति यत्र स्वरूपतः भेदः भवति तत्र कार्त्स्न्येन इति भवति पश्यतु दश घटत्वानि सन्ति इति मन्यता दश घटत्वानि सन्ति इति मन्यता एतानि घटत्वानि कार्त्स्न्येन भवन्ति तस्य कोऽर्थः दशापि घटत्वानि एकत्र भवन्ति इत्यर्थः न घटत्वम् एकमेव कार्त्स्न्येन एकत्र भवति तस्य कोऽर्थः घटत्वस्य बहवः अवयवाः सन्ति सर्वेपि अवयवाः अत्र सन्ति इत्यर्थः उभयमपि जातौ न भवति जातिः एका स्वरूपतः एका अतः दश घटत्वानि न सन्ति जातेः अवयवाः अपि न सन्ति एकत्वाद् अनवयवत्वाच्च निरवयवत्वादेव अवयवशः वृत्तिः असम्भाव्या तस्मात् व्यक्तिषु जातिर्वर्तते इत्येतावदेव अत्र वक्तुं शक्यते प्रमाणतः अवगमात् तत्र प्रश्नः भवता न कर्तव्यः व्यक्तिषु जातिः वर्तते इति प्रमाणबलात् अवगतं तावदेव तत्र कार्त्स्न्येन भवति वा भागशो भवति वा इत्यादिकं न विचारणीयं न कार्त्स्न्य भाग विभागः प्रमाणाभावात् असंभवाच्च इति वेदान्तेपि इयमेव रीतिः आश्रिता खलु अयमेव सिद्धान्तः कृत्स्नप्रसक्तिनिरवयत्वशब्दकोपो वा वेदान्ते अस्मिन् विषये अधिकं द्रष्टव्यं चेत् न्यायसिद्धान्तजने आरम्भे वेदान्तदेशिकैः विस्तरेण उक्तमस्ति तैः एकं वाक्यम् अन्ते उक्तं शून्यवादव्यतिरिक्तवादे सर्वत्रापि अयं प्रश्नः इदं चोद्यं भवत्येव इति लिखितं शून्यवादे तु इदं चोद्यं न भवति योगाचारमतेपि भवति ज्ञानस्य नीलाकारः पीताकारश्च भवति इति उच्यते किल किं ज्ञानस्य नीलाकारसम्बन्धः अवयवशः भवति वा सर्वात्मना ज्ञाने नीलाकारः सम्बध्यते वा इत्यादिकं तत् तेषां मते भवितुमर्हति इति तैः लिखितं योगाचारमतेपि अस्मिन् विषये वैशेषिकैः समाधानम् उक्तमस्ति अहम् अनन्तरं पठित्वा वदामि अस्माकं गुरवः रामानुजताताचार्यः
तैः अस्य समाधानं लिखितं वर्तते। अस्य समाधानं लिखितम्। अयं प्रश्नः सर्वेषु mateषु भवति। समाधानं तु वेदान्तिनः किं वदेयुः? शास्त्रं प्रमाणमिति वदेयुः। एवमेव रीतिः श्रुता एवं श्रुतेस्तु शब्दमूलत्वात् इत्युक्तं तत्र। परन्तु वेदान्तिनः शास्त्रं प्रमाणमिति वदेयुः। परन्तु युक्त्या तैः समाधानं उक्तमस्ति। कदाचित् अहम् इदानीं विस्मृतवान्, स्मृत्वा वक्तुं शक्नोमि। अस्तु, अनन्तरं वदामि, श्वः वदामः।